गंगै अम्मन् देवस्थानम् इति क्षेत्र इति मन्दिरमध्ये अस्मि अहमिदानीं बाण्डूप् प्रताप् नगर् इति स्थाने बाण्डूप् वेस्ट् मध्ये प्रताप् नगर् मन्दिरस्य अन्तः गत्वा पश्यामः। बाण्डूप् वेस्ट् मध्ये अत्र प्रताप् नगर् इति स्थाने अत्र मुरुगमन्दिरमस्ति, मुरुगप्रतिष्ठा अस्ति, शिवप्रतिष्ठा अस्ति, तदनन्तरम् अय्यप्प चित्रमपि अस्ति। तत्र 18 सोपानानि अपि अस्ति। अत्र प्रताप् नगर् इति बाण्डूप् पश्चिमस्थाने अस्ति। जननिबिडस्थानमेव अत्र पार्किङ्ग् व्यवस्था अपि नास्ति। पञ्चाशत् वर्षपूर्वं मन्दिरस्य आरम्भः जातः इति अत्र मुख्यपूजारी माम् उक्तवान्। अत्र प्रायशः तमिळ्नाडुतः जनाः आगत्य एव मन्दिरस्य निर्माणं कृतवन्तः। टेम्पल् इस् मोर्। अत्र शिवपार्वती नन्दी विग्रहमस्ति। प्रतिमासं द्विवारम् अत्र विशेषपूजा भवति। तदनन्तरं शिवलिङ्गमस्ति। राधाकृष्णविग्रहमस्ति मन्दिरे। अपरं तदनन्तरं नन्दीविग्रहमस्ति। अत्र सर्वत्र अस्माकं हिन्दुमन्दिरे साई रामस्य अपि प्रतिष्ठा अस्ति। तदनन्तरं मुरुगमन्दिरमेव मुख्यमन्दिरं, मुरुगमन्दिरमेव। मुरुगप्रतिष्ठा अस्ति। अत्र 18 सोपानानि, तदनन्तरम् अय्यप्पप्रतिष्ठा अस्ति। एतदपि 50 वर्षपूर्वमेव एतस्य आरम्भः जातः इति अत्र मुख्यपूजारी महोदयः माम् उक्तवान्। अहम् अधिकं चित्रीकरणं न करिष्यामि। ते माम् अत्र अनुमतिं दत्तवन्तः, किन्तु अहम् अधिकम् अत्र न चित्रीकरणं करिष्यामि इति चिन्तयित्वा झटिति एव मम चित्रीकरणस्य समापनं करिष्यामि। अद्य 24,200 वर्षस्य डिसेम्बर् मासस्य 21 दिनाङ्कः शनिवासरः। कोल्लवर्षं 1200 वर्षस्य मण्डलमासकालमेव। मण्डलमासे धनुमासम् अभवत् इदानीं। मण्डलमासस्य 36 दिनाङ्कः एव अद्य। बहु विशेषसमयः एव। अतः जनाः आगत्य अद्य मन्दिराणां दर्शनं कुर्वन्तः सन्ति।